श्री आदिशंकर विरचित गुरु अष्टकम् शरीरम स्वरूपम यथा वा कलत्रम यशश्चारुचित्रम धनम मेरुतुल्यम गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं कलत्रम धनम पुत्र पौत्रादि सर्वं गृहं बांधवा सर्वमेतद्धि जातम् गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं षडंगादि वेदो मुखे शास्त्र विद्या कवित्वादि गद्यं सुपद्यं करोति गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचार वृत्तेषु मत्तो न चान्यः गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं क्षमा मंडले भूप भूपाल बृंदै सदा सेवितं यस्य पादारविंदम् गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं यशो मे गतम दिक्षु दान प्रतापात् जगद्वस्तु सर्वं करे यत् प्रसादात् गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं न भोगो न योगो न वावाजिराजौ न कांता मुखे नैव वित्तेषु चित्तम् गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं अरण्ये न वा स्वस्वगेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये गुरोरंघ्रिपद्मे मनश्चेन्न लग्नम ततः किं ततः किं ततः किं ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद् वांछितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्